अस्मानि देवसवितुर्दुरितानि परासु वा यद्भद्रं तन्न आसु वा वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् श्रौत्रार्हन्ति च नैरुण्यैर्महर्षिभिर्हृदिमन्तोष्टुयमानोऽप्यगुणो विभृतिजयते तराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च मान्याः। हाँ अस्तु नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भगवद्भ्यः श्रोतृभ्यः मन्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य स्वरप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य द्वितीयः पाठः गतपाठः अस्माकं क्रमे प्रवृत्तः अभूत्। तत्र धातुस्वरेषु केचन विशेषाः पठिताः। सूत्रद्वयम् अस्माभिः गते पाठे विचारितम्। एकं तावत् अभ्यस्तानामादिः इति। अभ्यस्तानामादिः इत्येतस्य सूत्रस्य अस्माभिः दृष्टः यत् तत्र ಬಲ್ಲಿಗೆ ಓಡುತ್ತಾರೆ ನಾರತ್ವ ಸಾಪಾಟ್ ಸಾಟುರ್ಯಾ म्यूट् कृतवान्। तत्र अनुदात् किम् अभ्यस्तानामादिः इति तत्र अनिट्यजादौ लसारुधातुके परे अभ्यस्तानामादिरुदात्तः इति सूत्रस्य अर्थः दृष्टः। ये ददति प्रियावसु इति ददति इत्यत्र आदिरुदात्तता दृष्टा ततः च परत्वात् चित्स्वरमयं बाधते इत्युक्तम्। दधाना इन्द्रे दधाना इत्यत्र शानचः चित्वात् चित्स्वरः प्राप्तः चितः इत्यनेन अन्तोदात्तः तस्यापि अनेन बाधः क्रियते इति तत्र दृष्टम्। ततः अनुदात्ते च इति सूत्रं पठितम्। अविद्यमानोदात्ते अविद्यमानोदात्ते लसार्वधातुके परे अभ्यस्तानाम् आदिरुदात्तः स्यात् इति सूत्रस्य अर्थः दृष्टः। दधासि रत्नं द्रविणं च दाशुषे अत्र दधासि इत्यत्र अस्माभिः आदिरुदात्तत्वस्य विधानं दृष्टं। किञ्च अविद्यमानोदात्तेति विग्रहकरणस्य प्रयोजनं काशिकायां प्रत्युदाहरणरूपेण अपि चर्चितम्। एषः द्वितीयः पाठः धातुस्वरप्रकरणस्य आसीत्। इदानीं तृतीयः पाठः अस्माकं क्रमे स्वरप्रकरणस्यास्य प्रवृत्तः भवति। तत्र आरब्धो भवति। तत्र अग्रिमं सूत्रं पठामः। अपि च गते पाठे पठिताः विषयाः भवतां स्पष्टाः स्युः। यदि कश्चन तत्र प्रश्नः वयं विचारयितुं शक्नुमः। अन्यथा इदानीम् अग्रिमं सूत्रं पठ्यते। भ्रीः मदधन धन दरिद्रा जागरां प्रत्ययात् पूर्वं पिति इति अस्ति सूत्रम्। अत्र भी इत्यादीनां धातूनां इतरेतरयोगद्वन्द्वः वर्तते। भीश्च ह्रीश्च भीश्च ह्रीश्च भी भी निभी भये ततः ह्री लज्जायाम् एवं सन्ति खलु। भ्रियधारणपोषणयोः भ्रियभरणे हू दानादनयोः इत्येवं सन्ति खलु। मदी हर्षे जनि प्रादुर्भावे ततः तथैव धन दरिद्रा दरिद्र आदितधातुः अस्ति एषः आकारः यस्य इत् भवति। पुनः जागृ निद्राक्षये इति च धातुः अत्र विवक्षितः। एतेषाम् इतरेतरयोगद्वन्द्वः भवति। षष्ठीविभक्तेः बहुवचनान्तम् एतत् प्रथमं पदं वर्तते। हम्म। ततः प इत्यस्य सः पित् तस्मिन् पिति एवमत्र बहुव्रीहिः अवगन्तव्यः। ततः पूर्वं प्रत्ययात् पूर्वम् इत्यपि अस्ति खलु। तर्हि तद् प्रत्ययात् इति पञ्चम्यन्तम् अस्ति। पूर्वम् इति प्रथमान्तम् सामान्येन पुंसकमत्र वर्तते। अस्तु अभ्यस्तानामादिः इत्यतः अभ्यस्तानाम् इत्यनुवर्तते। किञ्च
तास्यनुदात्तिङ् इदुपदेशाल्लसार्वधातुकम् सार्वधातुकम् अनुदात्तमन्यमगम् इत्यतः लसार्वधातुकम् इत्यनुवर्तते। आम्। ततश्च कर्षात्ततो घञोन्त उदात्तः इत्यतः उदात्तः इति च अनुवर्तते। सूत्रार्थं पश्यामः। भी प्रभृतीनां भी प्रभृतयः एते ये धातवः पठिताः सन्ति। भी ह्री भृ हु मद जन धन दरिद्र जागृ नवधातवः एते सन्ति। अभ्यस्तानाम् एते यदा अभ्यस्तसंज्ञकाः भवन्ति अभ्यस्तता च कथं लभ्यते इति वयं जानीमः। पिति लसार्वधातुके परे नाम लस्य स्थाने आगतः सार्वधातुकसंज्ञकः कश्चन प्रत्ययः सः पित् स्यात्। पितः च त्रयः सार्वधातुकसंज्ञकाः सन्ति तिङ्क्षु इति वयं जानीमः। तिपु सिपु निपु इति एते परे प्रत्ययात् पूर्वम् प्रत्ययात् पूर्वम् एतदत्र अस्ति विशेषः अयं विशेषः प्रत्ययात् प्राक्तनः यः स्वरः सः उदात्तः भवति अथवा प्राक्तनः यः अच् सः उदात्तः भवति इति सूत्रस्य अर्थः इति अस्ति। एवञ्च प्रकृते भी ह्री भृ एतत् सम्बद्धानि उदाहरणानि पश्चात् काशिकायां द्रक्ष्यामः। ग्रन्थकारेण साक्षात् अत्र हु धातुः स्वीकृतः हु तस्य उदाहरणम् अधुना पश्यामः। योऽग्निहोत्रं जुहोति इति अस्ति। यदि प्रकृते जुहोति इत्यत्र अस्ति विचारः। हम्म, हा हुदानादनयोः दानार्थे अदनार्थे च अदनं नाम भक्षणं परन्तु दानम् अदनं च अत्र तदेव याज्ञिकः याज्ञिकं दानं याज्ञिकमेव च अदनं हु धातुना विवक्ष्यते नाम यज्ञसम्बन्धि सम्बद्धकर्मणि एव दानं वा अदनं वा अग्नये यत्किमपि दद्मः तत् दीयमानस्य पदार्थस्य अदनं करोति खलु भक्षणं करोति खलु अतः तदर्थे एषः धातुः उपयुज्यते। अस्तु तर्हि पश्यन्तु जुहोति इत्यत्र आम् लट् तिपु शपु शपः जुहोत्यादिभ्यः श्लुः इत्यनेन श्लुः भवति पुनः धातोः द्वित्वम् एतत् सर्वं कृत्वा जुहोति इति सिद्धं भवति खलु अभ्यासकार्यादिकं कृत्वा जुहोति इति जायते। हम्म। तर्हि अत्र सूत्रस्य निमित्तानि द्रष्टव्यानि भी प्रवृत्तिषु हु धातुः अस्ति परतः ति इति पित् लसार्वधातुकम् अस्ति प्रत्ययञ्च अस्ति अतः अस्मात् प्रत्ययात् पूर्वम् पुनश्च अभ्यस्तसंज्ञकः एतावान् भागः अत्र अस्ति अभ्यस्तसंज्ञके अपि तत्र आदिरुदात्तता प्राप्ता वस्तुतः केन अभ्यस्तानामादिः इत्यनेन परन्तु अत्र आदिरुदात्तता नापेक्षिता आदिः अत्र उदात्तः नापेक्षितः आद्युदात्तता अत्र नापेक्षिता अत्र तु अभ्यस्तसंज्ञकस्य प्रत्ययात् पूर्वं यः स्वरः सः उदात्तः भवति तावदेव पित् प्रत्यय पित् लसार्वधातुकप्रत्ययात् पूर्वं तर्हि पित् लसार्वधातुकप्रत्ययः कः अत्र ति अस्ति अतः अस्मात् पूर्वम् अत्र ओकारः अस्ति सः अत्र उदात्तः भवति उदात्तः यदा जातः तदा किम् अस्ति खलु तत् अनुदात्तं पदमेकवर्जने तेन जु ति एतौ द्वौ अपि अनुदात्तौ कृतौ जु इत्यत्र तु उकारः अनुदात्तः भवत्येव परन्तु उदात्तात् अनुदात्तस्य स्वरितः इति नियमेन ति इत्यत्र विद्यमानः यः इकारः सः स्वरितः सम्पद्यते जुहोति इति रूपं सिद्धं भवति मान्यः स्पष्टम् ति इत्यस्य स्वरितः एकवारं सूत्रं वदति वा उदात्तः उदात्तादनुदात्तस्य स्वरितः हा हा अस्तु उदात्तात् परतः यः अनुदात्तः भवति सः स्वरितः भवति अनुदात्तः च एषः पूर्वम् अनुदात्तं पदमेकवर्जमित्यनेन कृतः
अस्तु महोदय, समीचीनम्। समीचीनं समीचीनम्। अवगतं खलु? नव्यया अपि अवगतम्? आं महोदय, तत्र अन्म्यूट् एव न जातं, तत्र द्विवारं क्लिक् भवतु करणीयम् अस्तु अस्तु, तत्र। कदाचित् भवति। कदाचित् भवति। सम्यक्, तर्हि अग्रे मद धातुः अपि अस्ति खलु? मदः अपि एकम् उदाहरणम्। एषः एतत् सूत्रं तु पूर्वसूत्रस्य अपवादभूतसूत्रमस्ति वा? अधुना आम् अभ्यस्ताम् आदि इति सूत्रस्य अपवादः भवति किल? आम् सत्यं वा महोदय? आम् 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 मान्यः, श्रूयते खलु? अस्तु। हा, श्रूयते श्रूयते, आम् आम् सम्यक्, अस्तु। आम्। मदी हर्षे, मद इति अस्ति तत्र, मद। हम्म। तर्हि तत्र हा, ममत्तु नः परि ममत्तु नः परिज्मा इति कुत्रचित् वेदे प्रयुक्तं वर्तते। तत्र ममत्तु इत्यत्र अस्ति विचारः, ममत्तु। हम्म। तर्हि मद धातुः यः अस्ति ततः लोट् भवति, पुनश्च लोटः तिपु भवति, एरुः भवति इति वयं सर्वं जानीमः खलु? ततश्च प्रकृते शप् इति विकरणप्रत्ययः आयाति। मदीहर्षे, एषः धातुः षण्विकरणः खलु? पश्यामः एकवारं धातुपाठः। मदीहर्षे, हाँ मदीहर्षग्लेव, हाँ षण्विकरणोऽपि अस्ति। हर्षे ग्लेपनः, शब्दीकरणोऽपि अस्ति। अस्तु अस्तु, भवतु भवतु। शब्दीकरणं स्वीकुर्मः। प्रकृते शब्दीकरणः एषः धातुः यदि स्वीकृतः, तर्हि प्रकृते किं भवति? शपः स्थाने ममत्तु, ममत्तु हाँ, शपः स्थाने श्लुः भवति। परन्तु छान्दसः एषः प्रयोगः खलु, लोके न भवति। अतः बहुलं छन्दसि अधिप्रभृतिभ्यः शपः न न किमस्ति, जुहोत्यादिभ्यः श्लुः। ततः परं तत्र बहुलं छन्दसि इत्यपि पठ्यते प्रायः, दर्शयामि पश्यामि। बहुलं सूत्रपाठः, जुहोत्यादिभ्यः श्लुः। आह, साक्षात् अग्रिममेव अस्ति, बहुलं छन्दसि। छन्दसि इदं बहुलं प्रवर्तते, नाम शपः स्थाने। नाम जुहोत्यादिगणीयः धातुः नास्ति चेदपि अन्यस्य अन्यस्मात् अन्यस्मिन् गणे पठिता धातोः परतः विहितस्य शपः अपि श्लुः भवति, बहुलं छन्दसि वेदे, वेदे भवति। अस्तु, तर्हि शपः श्लुः जातः शब्दीकरणस्य, शब्दीकरणात् मद् धातोः परतः विद्यमानस्यापि शपः अत्र श्लुः जातः। अतः श्लौ इत्यनेन द्वित्वं भवति धातोः। तर्हि मद् मद् तु, तु नाम ति एतस्य तु इति कृतः अस्ति खलु। अभ्यासकार्यं हलादिशेष इत्यादिकं। म मद् तु, खरिच इत्यनेन दकारस्य तकारः म मत् तु ममत्तु इति जायते। तर्हि अत्रापि तु इति लसारोधातुकमस्ति, पित् अस्ति अतिदेशेन। अतः अत्र भीह्री भृहुमद इत्यादि सूत्रद्वारा प्रत्ययात् प्राक्तनस्य मकारोत्तरवर्तिनः, अपि च एतत् पश्यन्तु, एतावान् भागः अभ्यस्तसंज्ञकः अपि अस्ति। नाम भीह्री इत्यादि सूत्रस्य सर्वाणि निमित्तानि सन्ति। अतः मकारोत्तरवर्ती यः अकारः स उदात्तः भवति। ततः तदेव पूर्ववत् उदात्तादनुदात्तस्य स्वरितः किञ्च किं तत् न अनुदात्तं पदमेकवर्जम्, अपि च उदात्तादनुदात्तस्य स्वरितः इति स्वरितविधानेन ममत्तु इत्यत्र एवं स्वरव्यवस्था नियम्यते मान्याः। अवगतं वा? आं आं महोदय। महोदय, आं महोदय, अवगतम्। समीचीनम्। तत्र श्लू न प्राप्तम्, यतोहि वादिगणे अस्ति, परन्तु बहुलं छन्दसि हा इत्यनेन तत्र श्लू विधानं हा जातम् इति एव अस्ति किल? आम्, छन्दसि अस्तु। तु किमपि किमपि भवति। हा हा, सत्यं सत्यं। छन्दसि तु दृष्टानुविधिश्छन्दसि भवति इत्यपि अस्ति।
अस्तु तर्हि मद जनधातुसम्बद्धमपि एकम् उदाहरणम् एषः ददाति ग्रन्थकारः किं कथयति जजनत् जजनत् इति अस्ति पश्यन्तु अत्र जजनत् अत्र स्वरः लुप्तः लुप्तः न परन्तु लेखने किञ्चित् अत्र दोषः जातः अहं टङ्कयामि स्वरं जकारोत्तरवर्ति अकारः अत्र अनुदात्तः अस्ति अपर द्वितीयजकारोत्तरवर्ति अकारः उदात्तः नकारोत्तरवर्ति अकारः स्वरितः अस्ति एवं रीत्या अत्र अस्ति अस्तु यथा दद् अष्टाध्यायीं एतत् उदाहरणं न दत्तं महोदय जजनत् इति न दत्तं। कौमुद्यामपि नास्ति वा अष्टाध्याय्यां नास्ति सिद्धान्तकौमुद्यामपि नास्ति वा नास्ति नास्ति माता यद् वीरं तदेव अस्ति। जजनत् इति नास्ति न दत्तं किमर्थम्। पाठभेदः अस्ति परन्तु यतः अत्र अस्तु मम सविधे दृश्यते अपि च दधनत् एतदपि एवमेव अस्ति पश्यामः आदौ जजनत् इति पश्यामः प्रकृते जन जनने इति छान्दसः धातुः तस्मात् लेट् लकारः अस्ति मान्यायश कः लकारः अस्ति लेट् लकारः तत्र लेटः स्थाने तिप् भवति अपि च प्रकृते इकारलोपः अपि भवति तिपः इकारः अत्र लुप्यते लेटि अस्तु ततः प्रकृते लेटो डाटौ अनेन सूत्रेण तिपः पूर्वम् अडागमः भवति जन धातु खलु जन तिप् जन एतस्मात् पूर्वम् अडागमः लेटो डाटौ छान्दसि व्यवस्था सा लोके तु धातोः पूर्वं भवति परन्तु प्रत्ययात् पूर्वमपि वेदे कुत्रचित् भवति तर्हि जन अत् इति जातं जन अत् इति जातं तर्हि धातोः द्वित्वं जन जन अत् ज जन अत् ज जन अत् ज जनत् तर्हि अत्र प्रत्यये परतः यः प्राक्तनः स्वरः ज जन अत् नाम जन इत्यत्र यः स्वरः जकारोत्तरवर्ती अकारः सः उदात्तः भवति सः उदात्तः जायते ततः उदात्तादनुदात्तस्य स्वरितः इत्यादिकं किं तत् अनुदात्तं पदमेकवर्जम् उदात्तादनुदात्तस्य स्वरितः इत्यादिकं कृत्वा तत्र स्वरव्यवस्था ज्ञातव्या पश्यामः किं कथयति व्याख्याता अपि कथयति जजनत् दधनत् एकवारं पश्यामः जन जनने धन धान्ये आभ्यां लेट् तिपु इतश्च इति इकारलोपः लेटो डाटो इति अट् तथैव तथैव अतः एवं रीत्या अत्र अवगन्तव्यम् दध इत्यत्रापि सा एव व्यवस्था अस्ति मान्यः उक्तवान् खलु जन दधन जन जनने धन धान्य धन अत्र कः धातु एषः अपि छान्दसः एव धातुः वैदिकः धातुः अस्ति धन धातुः अतः अत्रापि धन धातोः तिप् तिपः त अवशिष्यते अडागमः तस्य भवति धातोः द्वित्वादिकम् एतत् सर्वं कृत्वा तत्र किं भवति भीह्री इत्यादि द्वारा लसारधातुकप्रत्ययात् प्राक्तनस्य स्वरस्य उदात्तता भवति ततः अत्र धन धन अत् ध धन अत् अभ्यासकार्यः अभ्यासकार्यं द धन अत् अतः अत् इति तत्र लसारधातुकत्वमेव भजते अवगम्यते खलु कुतः यतोहि अत्र अडागमः प्रत्ययस्य कृतः अस्ति त इति प्रत्ययस्य कृतः अस्ति अडागमः अतः द धन अत् अट् इति कश्चन प्रत्ययः अस्ति नाम ति इति प्रत्ययः आसीत् तस्य त इति अवशिष्टं तस्य अडागमः कृतः यदागमास्तद् गुणीभूतास्तद् ग्रहणेन गृह्यन्ते इति न्यायेन अट् सहितः एषः ति प्रत्ययः यस्य त अवशिष्यते सः तग्रहणेनैव गृह्यते इति भावः अतः दधनत् जजनत् अपि च इतश्च इत्यनेन तु टिल्लकाराणां ति इत्यस्य लोपः न उच्यते खलु ङिन्लकाराणामेव उच्यते एषः तु लेट् अस्ति कथम् इति चेत् अत्र भवति वेदे भवति अतः चिन्ता नास्ति वेदे तु दृष्टानुविधिश्छन्दसि भवति इत्युक्तत्वात्
वेदे तु अत्र द्वित्वमपि भवति, नाम अस्य जुहोत्यादिगणयन्त्रभावः अपि कर्तुं शक्यते, द्वित्वं भवति, श्लुः इत्यादिकं यथापेक्षं भवति इति अस्ति विषयः। अतः अत्रापि स्वरव्यवस्था भीह्रीहुमदजनधरि इत्यादि वार्तिकेन अवगन्तव्या। स्पष्टम् अन्यः अथवा अत्र कश्चन प्रश्नः? न महोदय, मया अवगतम्। वंशी जी? आम् आं महोदय, अस्तु अवगतम्। अस्तु। ततः मानकार्यमेव भवति, तत् अत् इति आगतं तदेव भेदः अस्ति इति समानमेव कार्यम्। दरिद्रा इति, अस्तु अस्य तु उदाहरणम् अत्र न दत्तं। जागृधातोः उदाहरणं दत्तं, जागर्षि इति। सम्यक्। जागर्षि इति एतद्विषये वयं जानीमः, जागृ निद्राक्षये इति धातुः भवति, अस्य तदेव लटि मध्यमपुरुषस्य एकवचने सिपि शपि, अपि च अधिप्रभृतिभ्यः शप् इत्यनेन तस्य लुक् भवति। पुनः धातोः ऋवर्णस्य गुणः भवति, रपरसंसः प्रवर्तते, जागर्षि इति सिद्ध्यति। अत्रापि समानमेव। पित् लसारुधातुकं पित् अस्ति सिप्, ततः पूर्वं गकारोत्तरवर्ती यः अकारः एषः भवति उदात्तः, ततः अनुदात्तं पदमेकवर्जं, किञ्च किं तत् उदात्तादनुदात्तस्य स्वरितः इति, एतत् सर्वं पूर्वदेव अस्ति। स्वरितः न दर्शितः तत्र महोदय। हाँ हाँ। गकारः तत्र स्वरितः भवेत् किल? हाँ न न न न स्वरितः नास्ति, क्षन्तव्य, अनुदात्तः एव अस्ति, जागर्षित्वम् इति अनुदात्तः एव अस्ति। एषः तो किमपि कथयति? शी सार्वधातुकप्रत्ययः अस्ति, तस्मात् पूर्वम् उदात्तः भवति वा? अत्र भिन्ना काचित् व्यवस्था अस्ति, प्रायः त्वम् इति शी- अस्मिन् सति त्वम् इति परतः अस्ति खलु, एतेन कश्चन अत्र सम्बन्धः अस्ति। अतः अत्र उदात्तादनुदात्तस्य स्वरितः इति नास्ति, अत्र शेषनिघातः एव भवति, नाम अनुदात्तं पदमेकवर्जम् इत्येव भवति इति भावः, स्वरितविधानं न भवति। गकारः उदात्तः एव तिष्ठति इति एव अस्ति वा? गकारः तु गकारोत्तरवर्ती अकारः तु भीह्रीहुमद इत्यादि सूत्रद्वारा उदात्तः कृतः, ततः हाँ हाँ। अनुदात्तं पदमेकवर्जम् इत्यनेन तत्र अनुदात्तः। शीत्यस्य स्वरितः भवेत् किल, तद् न भवति इति एव। शी इति स्वरितः भवेत् वस्तुतः, परन्तु अत्र स्वरितः न दृश्यते, अत्र तु अधः चिह्नं हाँ, स्थापितमस्ति, एतत् स्वरितः भवेत्। पाठभेदः अत्र द्रष्टव्यः, एकवारं पश्यामः काशिकां, किञ्च भीह्री इत्यादीनाम् उदाहरणानि अपि एकवारं पश्यामः। भीह्रीहुमदजः, एकं टैप् एव करोमि, भीह्री। 61192 महोदय, आम् आम्, षष्ठाध्याये। भी एतस्य किम् उदाहरणं दत्तवान् सः? ओ बिभेति, अच्छा, ओहो सम्यक्। जिह्रेति, बिभर्ति, भृधातुः बिभर्ति, जुहोति, ममत्तु, हा? जननद् इन्दरम् इन्द्रं, जननत् इन्द्रं, जजनत् इन्द्रं, हा? प्रकारे रूपं धनधान्ये। अत्र पश्यन्तु, स्वरितः दृश्यते। हाँ, न जागर्षि इति दत्तं, ति इति अस्ति अत्र तु। अस्तु अस्तु, मध्यम हा अत्र प्रथमपुरुषे प्रथमविभक्ति अस्ति। हाँ, तत्र अस्ति, अतः मध्यमपुरुषे। अस्तु, इतोपि पाठभेदः द्रष्टव्यः। ददाति, पुनः न न एतद् जागृ दरिद्रा, एतस्यापि उदाहरणं दत्तवान् अस्ति, दरिद्रति। काशिकायाः एतद् वैशिष्ट्यम्, एतत् क्रमेण सर्वाणि उदाहरणानि समग्रं पूर्णं च सूत्रार्थं ददाति। कौमुद्यां स्वमेधया अपि बहु किमपि ज्ञातव्यं भवति। महोदय, तत्र जागर्ति इत्यस्मात् पूर्वं दरिद्राति इति दत्तमस्ति, परन्तु अत्र भयादीनाम् इति किम् इति दलकृत्यादनन्तरं ओहो ददति। हा, एतत्तु प्रत्युदा, इति इति किम् इति अनन्तरं दरिद्रति इति दलकृत्यादनन्तरं दत्तमस्ति। एतत्तु प्रत्युदाहरणं सत्यम्, एतद् नास्ति अस्य उदाहरणमिति चिन्तयामि। कुतः भ्यादीनामिति किं नाम, भी इत्यादयः ये सन्ति एतेषामेव एषा व्यवस्था, प्रत्ययात् प्राक्तनस्य उदात्तता भवति। ये तु अत्र न पठिताः तेषां न भवति, यथा ददाति, अत्र आद्युदात्तता एव अस्ति। पिति इति, हा एतत्तु पित् सम्बद्धम् अस्ति प्रत्युदाहरणं। पिति इति किं नाम, अत्र दरिद्रति इति
अत्र पित् प्रत्ययः नास्ति, अत्र झि प्रत्ययः अस्ति, तस्य अदादेशः भवति। अतः प्रकृते किं जातं? प्रकृते लसारुधातुकप्रत्ययात् प्राक्तनस्य द्र इत्येतस्य दरिद्र अति, अति अस्ति अत्र प्रत्ययः। झि, झि इत्यत्र झकारस्य अदादेशः भवति अत्, अत् इ अति। तर्हि अस्तु अस्तु। दरिद्र अति। पुनः एतस्मात् प्राक्तनः यः स्वरः अस्ति सः रि इत्यत्र इकारः अस्ति, सः उदात्तः न भवति, अपि तु दकारोत्तरवर्ती, नाम आद्युदात्तता एव अत्र आगच्छति। उदाहरणं तु दरिद्रात् इति एकवचनम्, एकवचनस्य बहुवचनस्य दरिद्रति इति न भवति, यतः अत्र पित् लसार्वधातुकं परतः नास्ति, पित् लसार्वधातुकं तु दरिद्राति इत्यत्रैव अस्ति इति भावः। अपित् अस्ति, दरिद्रति इति कारणात्। बहुवचनमस्ति, अस्तु अस्तु। ओ बहुवचनमस्ति, यथा एवं। हा बिभ्यति, हा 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 ददति, सत्यं। ददति ददाति। तद्वत्। हा अस्तु अस्तु। स्पष्टं खलु? आं महोदय स्पष्टम्। तर्हि तत्र इकारः रि उत्तरवर्ति इकारस्य स्वरितः केन सूत्रेण भवति महोदय? उदात्तादनुदात्तस्य स्वरितः। ओ तदेव अस्तु। अतः अस्तु अस्तु। आद्युदात्तः आद्युदात्तः सः भवति। आद्युदात्तः तस्मात् रि इत्यस्य स्वरितः भवति। समान सत्यं किल महोदय? आम् आम्, तथैव अस्तु अस्तु। आद्युदात्तता च केन? दरिद्राति, दरिद्रा आद्युदात्तता केन स्यात्? बहुवचने दरिद्रति इत्यत्र तदपि अभ्यस्तादि इति सूत्रं तेन अभ्यस्तानामादि, परन्तु अभ्यस्ता अस्ति वा सः? दरिद्रा इति अभ्यस्तसंज्ञा नास्ति। तस्य विभूत्यादिगणे एव अस्ति किल? नास्ति वा? अभ्यस्तसंज्ञा कः? इत्यादिगणेव अस्ति, परन्तु अभ्यस्तसंज्ञा तु नास्ति ननु महोदय। अभ्यस्तसंज्ञा नास्ति। तर्हि तदस्ति खलु किं? न न, अनुदात्ते च एतस्य कृते अपि अभ्यस्तसंज्ञकमेव अपेक्षितं भवति। एकक्षणं पश्यामः। दरिद्रति, दरिद्रति, न न न, अभ्यस्तसंज्ञकाः तु अन्येपि सन्ति खलु। उभे अभ्यस्तम् इत्येव नास्ति, पश्यन्तु एकक्षणम्। उभे अभ्यस्तं, तत्र अभ्यस्तसंज्ञकस्य अभ्यस्तसंज्ञाविधायकं प्रकरणमेव अस्ति, जक्षित्यादयः षट्। अत्र तु नास्ति दरिद्र इति धातुः। तस्मिन्नेव अस्ति न, जक्षित्यादि षट् इत्यस्मिन् अत्र नास्ति वा? तर्हि जातं यदि तत्र अस्ति तर्हि पश्यामि। अस्ति महोदय, अस्ति अस्ति। खलु? दरिद्र अस्ति, दरिद्रति इति अस्ति न अत्र महोदय? अस्ति खलु? अस्ति। बस् काशिकायां बस् बस्, तर्हि तदेव शतकोटिदरिद्राणाम् अनन्तकोटिपायः। तर्हि अभ्यस्तसंज्ञा प्राप्नोति किल? भवति भवति। तस्मात् अतः अभ्यस्तामादि। अभ्यस्तानामादिः इत्येव। हा अस्तु। तर्हि आद्युदात्तः भवति, तस्मात् अनन्तरं स्वरितः भवति इत्येव सम्यक् किल? आम्। अस्तु। ततः किमस्ति? लिति। ल इत् यस्य सः लित्, तस्मिन् लिति। सूत्रार्थः अत्र न दत्तः, यद्यपि सरलः एव। प्रत्ययात् पूर्वम् उदात्त, नाम लित् प्रत्ययः यः अस्ति सः यदा परतः भवति, तादृशे लित् प्रत्यये परतः प्रत्ययात् पूर्वं यः अच् सः उदात्तः भवति इति अस्य अर्थः। पूर्वसूत्रात् प्रत्ययात् पूर्वमिति वर्तते, नाम अनुवृत्तिः आयाति इति। चिकीर्षकः इत्यस्ति। तर्हि सूत्रार्थः अवगतः खलु? लिति नाम लित् प्रत्ययः परतः अपेक्षितः, सः कः? चिकीर्षकः इत्यत्र णुल्, तस्य स्थाने खलु अकादेशः जातः अस्ति। महोदय, परन्तु लित् इति सर्वे लकाराः लित् भवन्ति किल? नास्ति वा? नैव नैव, लकारस्य इति संज्ञा न भवति कदापि। तस्मिन् स्थाने तिङ् प्रत्ययः। अस्तु। लट् लिट् इत्यादयः ये दशलकाराः,
तेषां तु न तेषु भवति। लकारस्य इति संज्ञा न भवति कदापि, तस्य स्थाने तस्तेष् आदेशाः भवन्ति। अस्तु अस्तु, तर्हि तत्र लुट् अन्येषां निर्बन्धः, अन्येषाम् अनुबन्धानाम् इति संज्ञा भवति तत्र, टकारस्य वा अकारस्य इकारस्य वा उकारस्य अस्तु, तर्हि लुट् ऋकारस्य इति तेषां भवति वा तत्र? वा। लुट् प्रत्ययः तदपि लिट् न भवति न? लित् भवति, सः तत्र तु भवति। तत्र णुल् ल्युट् इत्यादिषु विद्यमानः लकारः तु अनुबन्धः। अस्तु अस्तु। लट् लिट् इत्यादिषु विद्यमानः लकारः नानुबन्धः। अवगम्यते? आं तर्हि महोदय, आम् भगिनि। कथं न, अस्य किम् उत्तरम्? लट् लिड् इत्यादिषु विद्यमानः लकारः नानुबन्धः। णुल् ल्युट् इत्यादिषु विद्यमानः लकारः अनुबन्धः। कथम्? लकारस्य इत्संज्ञा भवति किल, वू स्थाने अकः आदेशः भवति। अस्तु, प्रश्नः भिन्नः। प्रश्नः कः? लडादिषु इति संज्ञा लकारस्य शङ्किता खलु। इतः लकारादि लकाराः तत्र तत्र न वुल् विभक्तपुत्तः इत्यस्य विभक्तिसंज्ञकाः भवन्ति इत्यर्थः वा? के? विभक्तिसंज्ञा तुस्माः इति दत्तं, न तु लकारः, अतः तन्न भवति। नूल् इत्यस्य लकारस्य इत्संज्ञा भवति न, नास्ति वा? भवति खलु। भवति, हलन्त्यम् इत्यनेन। हम्म, नकारस्य अपि तत्र इत्संज्ञा भवति, ऊ एव तिष्ठति किल। हम्म, चुटु इत्यनेन नकारस्य इत्संज्ञा भवति, तस्मात् लकार ऊ तिष्ठति, ऊ स्थाने यक् अक आदेशः भवति योरणाकौ इत्यनेन। समीचीनं। तद्भवतु। लिट् अस्ति वा नास्ति वा इति एव प्रश्नः वा? लट् लिट् इत्यादिषु लकारस्य इति संज्ञा किमर्थं न भवति? भवत्या एव शङ्किता खलु इति ओ संज्ञा। अस्तु अस्तु, लट् लिट् इति किमर्थं न भवति वा? अस्तु, तत्र तु अनुबन्धः नास्ति न, उपदेशावस्थायां नास्ति किल, एकस्य उपदेशावस्था। महोदय, तत्र लट् इत्यादिषु तत्र लकारोत्तरः यः अकारः अथवा तत्र उकारादिकं तत्सर्वं तत्र अनुनासिकः अस्ति इति तस्य लोपः भवति, तदा लकारः एव शिष्यते इति कृत्वा ननु। लशक्व तद्धिते। न शक्नोति। अवगतम्। किम् अव? प्रत्ययाद्याः लशकवर्गाः तद्धितवर्जाः इति संज्ञकाः भवन्ति। तर्हि लट् लिट् इत्यादयः प्रत्ययाः एव खलु। आम् अवगतम्, अधुना अवगतं महोदय। तु प्रत्ययः नास्ति किल, लट् लिट् इति प्रत्ययः भवति वा? किमर्थं नास्ति? लट् प्रत्ययः अस्ति। तर्हि किमर्थं न भवति महोदय? तदेव अहं पृच्छन्नस्मि। तदेव लशक्व तद्धिते इत्यत्र तत्र प्रत्ययादीनां लकारस्य शकारस्य कवर्गस्य च तत्र इत्संज्ञा इति न भवति इति कृत्वा तत्र न भवति इति महोदयैः उक्तमस्ति। भवति न, न लशक्व न तद्धिते भवति, तदेव न न भवति भवति। इति अहं वदामि, परन्तु किमर्थं न भवति इति मया प्रश्नः कृतः भवतां पुरतः। लशक्व लशक् तद्धिते इत्येव उत्तरं ननु महोदय। कथं? लशक्व तद्धिते इत्यनेन भवितव्यं, परन्तु तत्र तद्धितवर्ज्य तद्धितवर्जाः एव सन्ति लडादयः प्रत्ययाः। आम् आम् अतः तत्र विद्यमानस्य लकारस्यापि इति संज्ञा स्यात् खलु। तद्धिते तस्य लोपः इत्येव अस्य तर्हि तस्य उत्तरं जानन्ति वा न जानन्ति तर्हि अहं वदामि। भवद्भिरेव वक्तव्यम्। वदतु महोदय। यद्यपि एषः विषयः मया न आरब्धः, वंशी महोदया तत्र शङ्कितवती, अतः अहं तं विषयं गृहीतवान् तावदेव। तत्र पश्यन्तु, एषः विचारः वंशी महोदया तु पठितवती, भवती
नव्या महोदये, भवती सिद्धान्तकौमुद्याः सन्धिप्रकरणं पठितवती वा? आं पठितवती महोदय। तर्हि यदि भवतीभ्याम् उभाभ्यां तत् प्रकरणं पठितम् अस्ति, तर्हि एकं प्रश्नम् इतोपि पृच्छामि, ततः तस्य उत्तरं यदि यच्छन्ति तर्हि अत्रत्यम् उत्तरमपि लप्स्यते। आम् आम् प्रश्नः एवमस्ति, एचो यवायावः इत्यत्र अय आय अव आव इति एतेषाम् उपदेशानाम् अन्तिमस्य हलः यकारस्य वकारस्य च इतसंज्ञा किमर्थं न भवति हलन्त्यम् इत्यनेन? अस्तु अस्तु, तत् उपयोगः किमपि नास्ति किल, तस्य प्रयोजनं किमपि नास्ति न। इत्संज्ञा यदि भवति तस्य प्रयोजनं भवेत् किल। इत्येव सम्यक् एव स्मृतं। सत्यं किल महोदय, हम्म, सम्यक् अस्ति वा? एवमेवमेव सम्यक्। अस्तु अस्तु। नाम सूत्रकारः वृथा इतसंज्ञां न करोति। आम् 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 अवगतं महोदय, अवगतम् अधुना। इत्संज्ञायां प्रयोजनं भवति। एवमस्ति, तत्र यकारस्य लकारस्य च इत्संज्ञा क्रियते चेदपि प्रयोजनं किमपि नास्ति। इत्संज्ञया किं साधनीयम् इत्यस्ति विषयः। आम् अवगतं महोदय, अधुना स्मृतवती अहं। तत्र तद्वत् यदा वायामः इति भवता उक्तं तदा किञ्चित् चिन्तितवती, तदनन्तरम् अधुना स्मृतवती। तद्वत् अत्रापि लकारस्य इतसंज्ञायां प्रयोजनं नास्ति। नास्ति। एतत् लकारस्य विषये अपि मया श्रुतमासीत्, परन्तु तत्र त्वरितं स्फुरणं न जातं मम चिन्ता न अधुना। चिन्ता नास्ति। हा, तर्हि प्रकृते पश्यन्तु, लिति एतस्य सूत्रार्थं ध्यानेन पश्यन्तु। समयः कः? अच्छा, एतत् समापयामः, तथा मङ्गलं करिष्यामि। लित् प्रत्ययः यदा परतः भवति, तादृशे लिति प्रत्यये परतः पूर्वं यः प्रत्ययः, लिति इत्यत्र परनिमित्तसप्तमी अस्ति, लिति प्रत्ययादपि पूर्वं यः प्रत्ययः भवति, तस्मात् प्रत्ययादपि पूर्वं यः स्वरः सः उदात्तः भवति। एकक्षणम्, अत्र स्वराङ्कणं न कृतमस्ति, करणीयम्। चिकीर्षक इत्यत्र एषः अस्ति अनुदात्तः, चि इत्यत्र विद्यमानः, की इत्यत्र अस्ति एषः स्वरितः। सम्यक्, तर्हि पश्यन्तु, चिकीर्षकः इत्यत्र कृधातोः सन्नन्तः धातुः भवति चिकीर्ष इति। ऋत इद्धातोः अध्यनगमांसनिरुत् इद्धातोः धातोः द्वित्वादिकं सर्वं कृत्वा अभ्यासकार्यादिकं कृत्वा चिकीर्ष, सनः स एतस्य षत्वं भवति चिकीर्ष। चिकीर्ष इति सन्नन्तात् धातोः नुल् विधीयते, सः लित्, तस्य स्थाने अकादेशः, चिकीर्ष अका इति जायते। चिकीर्ष आका इति स्थिते पुनः अत्र अतो लोपः, चिकीर्ष इत्यत्र षकारोत्तरवर्णः अकारस्य लोपः, चिकीर्ष आका। तर्हि अका इति एतावान् यः भागः अस्ति सः अस्ति लित्। तादृशे लित् परतः यः प्रत्ययः, लिति प्रत्यये परतः यः प्रत्ययः, कः प्रत्ययः? क इति न, तस्मात् सनन्तप्रत्ययः अस्ति न, सनन्तप्रत्ययः। सन् प्रत्ययः। एकक्षणम्। हा, सन्नन्त प्रत्ययः। तर्हि ततः किमवत्? पूर्वम् उदात्तं स्यात्, तस्मात् प्राक्तनस्य अत्र उदात्तता विधीयते। तथा चेत् की इत्यत्र विद्यमानः की यः इत्यस्य उदात्तः भवेत् न। उदात्तता स्यात् खलु? अस्तु, अत्र स्वरः कोऽपि न दत्तः, कदाचित् मया एव दोषेण स्वरः स्थापितः, स्वरं पश्चात् स्थापयामि। तथा नास्ति महोदय, मया काशिका अवलोकिता अधुना। तत्र चि इत्यस्य अनुदात्तता, की इति तु तत्र उदात्तः एव अस्ति। की उदात्तः एव अस्ति षकार खलु? की उदात्तः अस्ति, षकारस्य उपरि स्वरितचिह्नम् अस्ति। अधुना सम्यक् आगतम्। अधुना तर्हि पश्यतु, इदानीं सम्यक्। तर्हि अक इति लिति परतः यः प्रत्ययः सन्, ततः प्राक्तनः
स्वरः की इत्यत्र विद्यमानः ईकारः सः उदात्तः भवति। ततः शेषनिघातः अर्थात् अनुदात्तं पदमेकवर्जं ततश्च उदात्तादनुदात्तस्य स्वरितः इत्यनेन अत्र स्वरितविधानं च भवति इति अत्र अवगन्तव्यम् इति द्वितीय एतस्य विषयस्ति। एवमेव अन्यानि अपि उदाहरणानि भवितुमर्हन्ति सन्नन्तानि चिकीर्षकः यथा तद्वद् अन्यदपि भवितुमर्हति। अन्ते महोदय तत्र ककारस्य किं जायते? कः इति अस्ति न, तत्र किं जायते तत्र? चिकीर्षकः एतस्य कदाचित् सः तु उदात्तः एव लिखितः अस्ति तत्र काशिकायां, परन्तु कः किमर्थे भवद्भिरेव उदात्तः अथवा तदस्ति खलु उदात्तः एव एकश्रुतिः भवति वा? एकश्रुतिः वा द्रष्टव्या अत्र। अन्तोदात्तता तु द्रष्टव्या अस्तु। तद्विषये द्रष्टव्यम्। एतत् प्रायः एकश्रुतिः एव भवति मान्यः अत्र। स्वरितात् संहितायाम् अनुदात्तानाम् इत्यस्ति सूत्रं। व्याख्यातारं पश्यामः विषये किमपि वदति। चिकीर्षकन्नन्तारुणो लोपः ककारदुदात्तः न जालस्थाने अस्तु न न एतेन न चर्चितं। स्वरितात् संहितायाम् अनुदात्तानाम् इति अहं चिन्तयामि। एकश्रुतिः एकश्रुति अस्ति, एव भवति। एकश्रुतिः अत्र अस्ति। सूत्रं किमस्ति महोदय? स्वरितात् संहितायां। स्वरितात् संहितायाम् अनुदात्तानाम्। समुदात्तम्। तर्हि अद्य अलमे तावता इति चिन्तयामि। आम् आं महोदय। तर्हि अग्रिमसप्ताहे पश्यामः। मध्ये यदि क्वचित् मम समयः लभ्येत तर्हि सूचयिष्यामि, अन्यथा अग्रिमसप्ताहे यथा समयः अस्माकम् अस्ति मङ्गले बुधे शुक्रे च तथा वा किमपि पश्यामि। अन्यः कोऽपि प्रश्नः चर्चा वा अन्यः? अस्तु, मङ्गलम्। ॐ श्रौत्रार्हन्ति जणैर्पुण्यैर्महर्षिभिरहरितोष्टुयमानि त्रिगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तु पञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकाध्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमर्षिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य स्वरप्रकरणस्य अस्य एषः तृतीयः पाठः अस्माकं गृहे सम्पन्नताङ्गतः। अग्रिमे पाठे अग्रिमकक्षायां पुनः उपस्थिताः भविष्यामः। तावता नमस्सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः।